जल के ऊपर हाथ रखल जाओ। सभी नदी गंगा जी के ध्यान कल जाओ। ओम गंगे च यमुने चैव गोदावरी सरस्वती नर्मदे सिन्धु कावेरी जले सन्निधिं ब्रह्माण्डोदतीतानि करस्पृष्टानि चेरवे तेन सत्तं देवा तीर्थं देहि दिवाकर। अलत्रियाचमनम तीन बार जल पिलाइए। गंगा जल डालिए। ओम केशवाय नमः स्वाहा। ॐ नारायण नमः स्वाहा। ॐ नारायणाय नमः स्वाहा। हाथ। ॐ गङ्गायै नमः स्वाहा। हस्तो ॐ यमुनायै नमः स्वाहा। ॐ सरस्वत्यै नमः स्वाहा। हाथ धुल लीजिए। हस्तो प्रक्षालनम। बहुत थोड़ा और आगे आइए, आप भी आ जाइए थोड़ा आगे। आगे बढ़ जाइए, यहाँ तक आपके हाथ पहुंच जाए। टावल हटा ले जाए, में हाथ पोछे के बाद हाथ। ये आपका। ओम पवित्र पवित्रो वा धर्वा। पञ्चाङ्गव्याय पुण्डरीकाख्यं सभायाभ्यन्तरः पुनानो पुनानो पुण्डरीकाक्षः। यजमानस्य बालतिलककर्णाम्ब। ॐ स्वस्तेन इन्द्रो वृधसर्वाः, स्वस्तेनः पूषा विश्ववेदाः, स्वस्ति नस्तार्क्ष्यो अरिष्टनेमिः, स्वस्ति नो बृहस्पतिर्दधातु। स्वस्तस्य विनाशाच। पुनर्कन्यायवेदिरा विनायकं प्रिया नित्यां तान्मुदस्ते ब्रुवन्तु नः। ॐ मङ्गलं भगवान् विष्णु, मङ्गलं गरुडध्वजा, मङ्गलं पुण्डरीकाक्ष, मङ्गलाय तनो हरि। मेरा बड़ा वाला मेहमान नहीं आने वाली में हमारा स्वस्तस्य विनाशाख्य। विनायकं प्रिया नित्यां तान्मुदस्ते ब्रुवन्तु नः। यहाँ बैठो, नहीं, यहाँ बैठो। अच्छा, जाओ, जाओ। हस्ते जलं गृहीत्वा ॐ पृथिवेति मन्त्रस्य मेरोक्षे सुतलं छन्दः कुर्मो देवता आसने पवित्रकरणे विनियोगः। ॐ पृथिवीत्यार्ता लोका देवी त्वं विष्णादुदातं देवी पवित्रं कुरु चासनम्। शिखा स्पर्शः, शिखा के टच कीजिए। आप लोग हाथ लगा दीजिए, आप हाथ जोड़ जाए। और कैसे विरूपाक्षे मामजोडित भोजने तिष्ठते वन्दे चामुण्डे च पराजिते तिष्ठदन्तः। क्षेत्र के सभी देवी देवता का ध्यान करिए। ओम तिष्ठदंत महाकायो कल्पान्ते धनोपमा भैरवाय नमस्तुभ्यां। क्षेत्राधिपति श्री भैरवाय नमः। अपने गुरु और अपने माता पिताजी के चरण के ध्यान करे के बाद गुरुर् ब्रह्मा गुरुर्विष्णु गुरुर्देवो महेश्वर, गुरुर्साक्षात् परब्रह्म, तस्मै श्री गुरवे नमः। अखंड मंडला आकारं व्याप्तं येन चराचरं तत्पदं दर्शितं देव, तस्मै श्री गुरवे नमः। परात्पर गुरुभ्यो नमः। प्रमिष्ट गुरुचरण कमलेभ्यो नमः। श्री माता पितृ चरण कमलेभ्यो नमः। विष्णु स्मरण, भगवान विष्णु।